प्रविश्यामि तन्नो भवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः हीक्षाम्याख्यास्यामः मात्रा बलम् सावसन्तानः इत्युक्तशीक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसम् अथादस्संहिताया उपनिषदं व्याख्यास्यामः पञ्च इत्यासक्षते तथादिलोकम् पूर्वरूपम् यौरुत्तररूपम् आकाशस्कन्धिः वायुस्सन्धानम् इत्यदि लोकम् तथादिज्योतिषम् अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यदि द्यौषिजम् तथादिविद्यम् आचार्यपूर्वरूपम् देवासुतररूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यदि विद्यम् तथादिप्रजम् मातापूर्वरूपम् विधोत्तररूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यदि प्रजम् तथाद्यात्मम् अधराणुपूर्वरूपम् उत्तराहणोत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इमामहासंहिताः एवमेधामहासगुंहिता व्याख्यादा वेद सन्दीयते प्रजया वसुभिः ब्रह्मवर्चसेनान्नाद्येन स्वर्गेण लोकेन यत्सङ्गशा वृषभो विश्वरूपः छन्दोऽप्यो अस्य मृतात् सन्दबोव वेदो वेदया शृणोतु अमृतस्य एव धारणो भूयासम् शरीरं मे विसर्जनम् जिह्वा मे मधुमत्थमा कर्णाभ्याभूरि विश्वरूपम् ब्रह्मणः कोशोऽसि मेधया पिहितः मे गोपाय भावन्ति वितन्वाना वाणाशीरमात्मनः नासागुंसि मम कावस्य अन्नपाने सर्वदा ततो मे श्रियमावह ओमसां वसुभिः सह स्वाहा कामायन्तु ब्रह्मचारिणः स्वाहा यशोधनेशानि स्वाहा श्रेयान्वस्य सोऽसानि स्वाहा अन्वापकप्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मिन् सहस्रसारे देवगावं त्वयि मृजे स्वाहा यदा प्रवदायन्ति यथा मासा अगर्जरम् एवं मां ब्रह्मचारिणः आदरायन्तु सर्वदा स्वाहा प्रतिवेशोऽसि प्रमापद्यस्व पूर्ववस्तु वरिति वा एतात्तिस्रो हृदयः नासामुखस्मैतान्तवृत्तिम् महासमस्य प्रवेतयते तद्ब्रह्म आत्मा अङ्गान्यन्या देवताः भूरिदिवायं लोकः वैत्यन्तरिक्षम् स्वरित्यसौ लोकः मह इत्यादित्यः आदित्येन वा सर्वे लोका महीयन्ते पूरिति वा अग्निः भुवैरि वायुः वरित्यादित्यः अवैरि चन्द्रमा चन्द्रमसा वाव सर्वाणि योगीगुंसि महीयन्ते भूरिदिवारुषः वैदि सामाणि सुवरिर्यजो पुंसि महयति ब्रह्मा ब्रह्मणा सर्वे वेदा महीयन्ते पूरिति वै प्राणः भुवैश्च बालः वरिति ज्ञानः
सर्वे प्राणमहीयन्ते सदक्रसदक्रोऽव्याहृदयः वेद ब्रह्म य एषोऽन्दहृदय आकाशः अमृतो हिरण्मयः स्तन इवाबलं पदे यत्रासौ केशान्तो विवर्तते भूरित्यग्नौ प्रतिष्ठते वरित्यादित्ये आप्नोति स्वराज्यम् आत्मधिष्ठचुष्पदिः तदो भवति अध्यात्मप्राणारामं मन आनन्दम् इति प्राचीन योग्योपास्व अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि यद्यधिभूतम् प्राणो ज्ञानोपान उदानस्त्वमानः तत्सर्वमागुं सद्गुस्नावास्ति मज्जा कान्तं वा इदगुं कर्पम् ओमिति ब्रह्म ओमित्येतदनुकृति आत्मः अभ्यो श्रावयेत्याश्रावयन्ति ओगुं सोमिति शस्त्राणि सगुं सन्ति ओमिति ब्रह्मा प्रसौति ओमिति ब्राह्मण प्रवक्ष्यन्नाह ब्रह्मोपाप्नपानीति स्वाध्याय प्रवचने च भगवृष्टस्य वेरिवा पूर्णपवित्रो वाजिनी ममदमस्मि मेरा अमदोक्षितः वेदममुच्चाचार्यो देवासि नमनुशास्ति आचार्याय प्रियं दममाकृत्य प्रजातं दुम्माव्यवच्छेत्सि धर्मान्न प्रमदितव्यम् भूत्येन प्रमदितव्यम् देवपितृकार्याभ्यां न प्रमदितव्यम् पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव कर्माणि देवितव्यानि यान्यस्माकं सुचरितानि मोहितराणि तेषान्वयासनेन प्रस्रवितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् प्रिया देयम् धिया देयम् पिता देयम् अतयति कर्म विचिकित्सा भावृत विचिकित्सा स्यात् तत्र ब्राह्मणाः सम्मर्षिणः युक्ताः अलक्षाधर्मकामास्त्युः तत्र वर्तेथाः तत्र ब्राह्मणाः सम्मर्षिणः अलक्षाधर्मकामास्त्युः तेषु वर्तेथाः आदेशः एष उपदेशः वेदोपनिषत् वेदतनुशासनम् एवमुपासित
वेदितव्यम् एवमुचैतदुपास्यम् तन्नो मित्रशंवर्णः तन्नो भवत्पर्यमाणम् तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमः ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीद भक्तारमावीत् आवीन्मा आवीत् भक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यम् करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोति पराम् उपदेशाप्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितम् गुहायाम् परमेभ्यो वन्ने सोऽस्मृते सर्वान् कामान् सः ब्रह्मणादिपस्थिते ते तस्मात् पाये तस्मादात्मनागाधः सम्भूतः आकाशात् वायुः वायोरग्निः अग्नेरापः अद्यपृथिवी ओषधयः ओषधीभ्यो अन्नः अन्नात् पुरुषः पायेन पुरुषो नरसमयः चेतमे वशिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं वक्षं प्रतिष्ठा तदप्येतस्वोपधि अन्नात्मै प्रजा प्रजायन्ते आकाश्च पृथिवी कुसुमा आदो अन्ये नैव जीवन्ति अनैकतपियन्यन्तरः अन्नहुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वैते नमाप्नुवन्ति येन ब्रह्मोपासते अन्नहुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते यातान्यन्येन वर्धन्ते अद्यते निजभूतानि तस्मादन्नं तदुच्यते इति तस्मात् वाजे तस्मादन्नरसमयात् योऽन्तरात्मा प्राणमयः येनैष पूर्णः सवायेन पुरुषविदयेव पुरुषविदता अन्वयं पुरुषविदः अस्य प्राणये वशिरः प्राणो दक्षिणपक्षः पान उत्तरपक्षः आकाशात्मा पृथ्वी पुच्छं प्रतिष्ठा तदप्येतस्वोपधि प्राणं देवा अनुप्राणन्ते मनुष्या बसवस्य ये प्राणो हि भूतानामायुः तस्मात् सर्वौषधमुच्यते सर्वमेव त आयुर्यन्ते ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते इति तेजयेव दारेर आत्मा पूर्वस्य तस्मात् वाये तस्मात् प्राणमयात् योऽन्तरात्मा मनोमयः तेनैष पूर्णः सवायेन पुरुषविदयेव अस्य पुरुषविदता अन्वयं पुरुषविदः अस्य यजुरे वशिरः दक्षिणपक्षः वामोत्तरपक्षः आदेशात्मा सर्वाङ्गिरसमुच्यं प्रतिष्ठा तदप्येतस्वो भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो निर्वादिवेदिकदासनेति अस्तेज एव दारेर आत्मा यः पूर्वस्य तस्मात्मा ये तस्मान् मनोमयात् अन्योऽन्तरात्मा विज्ञानमयः येनैष पूर्णः सवायेन पुरुषविदयेव अस्य पुरुषविदता अन्वयं पुरुषविदः अस्य श्रुत्यै वशिरः उदं दक्षिणपक्षः सत्यमुत्तरपक्षः योगात्मा पुच्छं प्रतिष्ठा तदप्येतस्वो भवति विज्ञानं यज्ञं तनुते ब्रह्माण्डनिवेदितः विज्ञानं देवा सर्वे ब्रह्मचेत्रमुपासते विज्ञानं ब्रह्म चेत् वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समस्नुतैति अस्यैष एव शारीर आत्मा
तस्मात् यः पूर्वस्य तस्मात् वा ये तस्मात् विज्ञानमयात् आत्मानन्दमयः येनैष पूर्णः सदा